इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचको निक्षितः शास्त्री। आदौ मुख्यवार्ताः। प्रधानमन्त्रिणा नरेन्द्र मोदिना जनानाम् आवाहनं कृतं यत् ते विचारं कृत्वैव मतदानं कुर्युः। कारणमस्ति यत् आगामि 25 वर्षाणि राष्ट्रस्य मध्यप्रदेशस्य अपि च अस्माकं यूनां भविष्यतः कृते अत्यन्तं महत्वपूर्णानि वर्तन्ते। केन्द्रीय गृह सहकारिता मन्त्रिणा श्री अमित शाहेन देशे जैविक कृषिकार्याणि संवर्धयितुम् आवश्यकतायां बलं प्रदत्तम्। राष्ट्रियान्वेषण विभागः मानव व्यापार प्रकरणे 10 राज्येषु अन्वेषणं कुर्वन्नस्ति। विदेश राज्यमन्त्री वी मुरलीधरन् जापान देशस्य 3 दिवसीय यात्रायै टोक्यो नगरं प्राप्तवान्। अपि च पुरुषाणाम् ICC विश्वचषक प्रतिस्पर्धायां पुणे नगरस्य MCA इति क्रीडाङ्गणे इंग्लैंड नीदरलैंड्स दलयोर्मध्ये क्रीडा सम्प्रति प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमन्त्रिणा नरेन्द्र मोदिना जनानाम् आवाहनं कृतं यत् ते विचारं कृत्वैव मतदानं कुर्युः इति। कारणमस्ति यत् आगामि 25 वर्षाणि राष्ट्रस्य मध्यप्रदेशस्य अपि च अस्माकं यूनां भविष्यतः कृते अत्यन्तं महत्वपूर्णानि वर्तन्ते। तेन उक्तं यत् युवानः एव देशस्य प्रगतेः निश्चयं करिष्यन्ति। श्री मोदी मध्यप्रदेशस्य दमोहे भारतीय जनता पार्टी इति दलस्य अभ्यर्थिनां समर्थने जनसभां सम्बोधयन्नासीत्। सः उक्तवान् यत् इदं निर्वाचनं विधायकानां चयनार्थम् एव नास्ति, अपितु मध्यप्रदेशस्य विकासं नवीनं मार्गं प्रदातुम् अपि महत्वपूर्णं वर्तते। कांग्रेस इति दलं मिथ्यावचनानां प्रतिबिम्बम् इव अस्ति इति श्रीमोदिना उक्तम्। तेन उक्तं यत् कांग्रेस दलस्य इतिहासः असत्याधारितो वर्तते। भारतीय जनता पार्टी इति दलस्य सर्वकारेण जनकल्याणानां दिशि कार्यं कृतम्। जनकल्याणस्य योजनानां विषये प्रधानमन्त्रिणा उक्तं यत् आयुष्मान् भारत कार्यक्रमस्यान्तर्गतं 5 लाख रूप्यकाणि यावत् निःशुल्कोपचार योजनया निर्धनपरिवाराणां 1 लाख कोटितोप्यधिक रूप्यकाणां लाभो जातः। प्रधानमन्त्रिणा उक्तं यत् प्रधानमन्त्री आवास योजनान्तर्गतं अधुना यावत् 4 कोटितोप्यधिक गृहाणि विनिर्मितानि सन्ति। कृषि सम्मान निधि विषये श्रीमोदिना उक्तं यत् भारतीय जनता पार्टी इति दलस्य डबल इंजन इत्यस्य सर्वकारः कार्यक्रमस्यान्तर्गतं 12,000 कोटि रूप्यकाणां व्ययं कुर्वन्नस्ति। केन्द्रीय गृह सहकारिता मन्त्रिणा श्री अमित शाहेन देशे जैविक कृषि कार्याणि संवर्धयितुम् आवश्यकतायां बलं प्रदत्तम्। श्री शाहेन अद्य उक्तं यत् प्रधानमन्त्रिणा नरेन्द्र मोदिना आजादी का अमृत महोत्सव इत्यस्मिन् कार्यक्रमान्तर्गतं अस्मिन् काले भारतम् आत्मनिर्भरं कर्तुम् अनेकानि लक्ष्यानि सुनिश्चितानि सन्ति। अपि च जैविक कृषिः अपि एतेषु एकं लक्ष्यमस्ति। श्री शाहेन देशे जैविक कृषेः क्षेत्रे 50% लक्ष्यं प्राप्तुं बहुआयामी दृष्टिकोणं स्वीकर्तुम् आवश्यकतायां बलं प्रदत्तम्। सः कीटनाशकानाम् अत्यधिक प्रयोगस्य प्रभावाणाम् उल्लेखम् अपि कृतवान्। अपि च एतेषां प्रयोगं न्यूनं कर्तुम् अपि उक्तवान्। अस्मिन् अवसरे सः राष्ट्रिय सहकारी ऑर्गेनिक्स लिमिटेड अस्य प्रतीकचिह्नस्य अन्तर्जालीय पत्र संकेतस्य अपि च पुस्तिकायाः अनावरणं कृतवान्। संस्कृत वार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन AIR चलदूरभाषीय तन्त्रांशे उपलब्धो भविष्यति। राष्ट्रिय राजधान्यां वायु गुणवत्ता सूचकाङ्कः AQI इति अद्य प्रातः पुनः अति गभीर वर्गे परिणतः, यतः तस्य सीमान्तरूपेण परिष्कारः अति निम्नवर्गे अभवत्। केन्द्रीय प्रदूषण नियन्त्रण मण्डलस्य CPCB इत्यस्य अनुसारम् आनन्द विहारे प्रातः 7 वादने वायु गुणवत्तायाः स्तरः 52 उत्तर 400 मितम्
आर्के पुरम स्थाने 33 पंजाबी बाग नगरे 60 ITO स्थानके 13 च समंकितम्। सर्वोच्च न्यायालयेन ह्यः एव पंजाब हरियाणा उत्तर प्रदेश राजस्थान राज्य सर्वकारेभ्यः सस्य अवशेष दहनस्य स्थगनादेशः प्रदत्तः। दिल्ली नगरस्य सर्वे विद्यालयाः श्वः आरभ्य 18 दिनाङ्कपर्यन्तं पिहिताः भविष्यन्ति। दिल्ली नगरस्य शिक्षा विभागेन अद्य अस्मिन् विषये आदेशः प्रदत्तः। राष्ट्रिय राजधान्यां प्रतिकूल वातावरणं प्रदूषण स्तरं च वर्धमानं दृष्ट्वा एषः निर्णयः कृतः अस्ति। दिल्ली सर्वकारेण निर्गतेन आदेशेन उक्तं यत् सर्वे विद्यालयाः नवम्बर मासस्य 9 दिनाङ्कात् 18 दिनाङ्कपर्यन्तं शिशिरविरामत्वेन पिहिताः भविष्यन्ति। तत्रोक्तं यत् शिशिरविरामस्य अवशिष्टभागस्य विषये आदेशाः यथाकालं निर्गताः भविष्यन्ति। राष्ट्रियान्वेषण विभागः NIA इति मानव व्यापार प्रकरणे 10 राज्येषु अन्वेषणं कुर्वन्नस्ति। एतानि राज्यानि त्रिपुरा, असम, पश्चिम बंगाल, कर्णाटक, तमिलनाडु, तेलंगाना, हरियाणा, पुडुचेरी, राजस्थान, जम्मू काश्मीराश्च सन्ति। विदेश राज्य मंत्री वी मुरलीधरन् जापान देशस्य 3 दिवसीय यात्रायै टोक्यो नगरं प्राप्तवान् अस्ति। सः सामाजिक माध्यमेषु एकस्मिन् लेखमध्ये अलिखत् यत् भारतं जापानं च प्राचीन ऐतिहासिक सम्बन्धेषु सहकृत मूल्येषु च मूलभूतां विशेषां सामरिकीं वैश्विकीं च सहभागितां पोषयतः। यात्रावधौ असौ मन्त्रिभिः, व्यापार नेतृभिः, शिक्षाविद्भिः, भारतीय प्रवासिभिश्च सदस्यैः सह सभायां सहभागितां करिष्यति इति अपेक्षते। सः टोक्यो नगरम् अतिरिच्य क्योटो नगरं, हिरोशिमा नगरं, ओइटा नगरं च गमिष्यति। ओइटा नगरस्य रित्सुमेकान् एशिया प्रशान्त विश्वविद्यालये भारतम् उदीयमानं विश्वं च इति विषये व्याख्यानम् अपि सः प्रदास्यति। महाराष्ट्रं गोवा नगरे 37तमायां राष्ट्रिय क्रीडायां 102 पदकचिह्नं पारं कृत्वा प्रथमं दलं सञ्जातम्। ट्रायथ्लॉन मिश्रित रिले क्रीडायां मानसी मोहिते इत्यनया 200तमं पदकं प्राप्तं, यद्धि स्वर्णपदकम् आसीत्। अस्यां क्रीडायां महाराष्ट्रं दलं प्रथमे स्थाने वर्तते। ICC क्रिकेट चषक पुरुषाणां प्रतिस्पर्धायां पुणे नगरस्य MCA इति क्रीडाङ्गणे इंग्लैंड नीदरलैंड्स दलयोर्मध्ये क्रीडा सम्प्रति प्रचलति। पूर्वं क्रीडता इंग्लैंड दलेन 39 धावनाङ्काः समर्जिताः। बेन स्टोक्स इत्यनेन सर्वाधिकाः धावनाङ्काः समर्जिताः। अन्ते मुख्यवार्ताः पुनरेकवारम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना जनानाम् आवाहनं कृतं यत् ते विचारं कृत्वैव मतदानं कुर्युः इति। कारणमस्ति यत् आगामि 25 वर्षाणि राष्ट्रस्य मध्यप्रदेशस्य अपि च अस्माकं यूनां भविष्यतः कृते अत्यन्तं महत्वपूर्णानि वर्तन्ते। केन्द्रीय गृह सहकारिता मन्त्रिणा श्री अमित शाहेन देशे जैविक कृषि कार्याणि संवर्धयितुम् आवश्यकतायां बलं प्रदत्तम्। राष्ट्रियान्वेषण विभागः मानव व्यापार प्रकरणे 10 राज्येषु अन्वेषणं कुर्वन् अस्ति। दिल्ली नगरस्य सर्वे विद्यालयाः श्वः आरभ्य 18 दिनाङ्कपर्यन्तं पिहिताः भविष्यन्ति। दिल्ली नगरस्य शिक्षा विभागेन अद्य अस्मिन् विषये आदेशः प्रदत्तः। विदेश राज्य मंत्री वी मुरलीधरन् जापान देशस्य 3 दिवसीय यात्रायै टोक्यो नगरं प्राप्तवान्। अपि च पुरुषाणां ICC विश्वचषक प्रतिस्पर्धायां पुणे नगरस्य MCA इति क्रीडाङ्गणे इंग्लैंड नीदरलैंड्स दलयोर्मध्ये क्रीडा सम्प्रति प्रचलति। इंग्लैंड दलेन 39 धावनाङ्कानां लक्ष्यं प्रदत्तमस्ति इति वार्ताः।